श्री अय्यप्प अष्टोत्तरशतनामावली। ॐ महाशास्त्रे नमः। ॐ महादेवाय नमः। ॐ महादेवसुताय नमः। ॐ अव्ययाय नमः। ॐ लोककर्त्रे नमः। ॐ लोकभर्त्रे नमः। ॐ लोकहर्त्रे नमः। ॐ परात्पराय नमः। ॐ त्रिलोकरक्षकाय नमः। ॐ धन्विने नमः। ॐ तपस्विने नमः। ॐ भूतसैनिकाय नमः। ॐ मन्त्रवेदिने नमः। ॐ महावेदिने नमः। ॐ मारुताय नमः। ॐ जगदीश्वराय नमः। ॐ लोकाध्यक्षाय नमः। ॐ अग्रगण्याय नमः। ॐ श्रीमते नमः। ॐ अप्रमेयपराक्रमाय नमः। ॐ सिंहारूढाय नमः। ॐ गजारूढाय नमः। ॐ हयारूढाय नमः। ॐ महेश्वराय नमः। ॐ नानाशास्त्रधराय नमः। ॐ अनघाय नमः। ॐ नानाविद्याविशारदाय नमः। ॐ नानारूपधराय नमः। ॐ वीराय नमः। ॐ नानाप्राणिनिषेविताय नमः। ॐ भूतेशाय नमः। ॐ भूतिदाय नमः। ॐ भृत्याय नमः। ॐ भुजङ्गाभरणोज्ज्वलाय नमः। ॐ इक्षुधन्विने नमः। ॐ पुष्पबाणाय नमः। ॐ महारूपाय नमः। ॐ महाप्रभवे नमः। ॐ मायादेवीसुताय नमः। ॐ मान्याय नमः। ॐ महनीयाय नमः। ॐ महागुणाय नमः। ॐ महाशैवाय नमः। ॐ महारुद्राय नमः। ॐ वैष्णवाय नमः। ॐ विष्णुपूजकाय नमः। ॐ विघ्नेशाय नमः। ॐ वीरभद्रेशाय नमः। ॐ भैरवाय नमः। ॐ षण्मुखप्रियाय नमः। ॐ मेरुशृङ्गसमासीनाय नमः। ॐ मुनिसङ्घनिषेविताय नमः। ॐ देवाय नमः। ॐ भद्राय नमः। ॐ जगन्नाथाय नमः। ॐ गणनाथाय नमः। ॐ गणेश्वराय नमः। ॐ महायोगिने नमः। ॐ महामायिने नमः। ॐ महाज्ञानिने नमः। ॐ महास्थिराय नमः। ॐ देवशास्त्रे नमः। ॐ भूतशास्त्रे नमः। ॐ भीमहासपराक्रमाय नमः। ॐ नागहाराय नमः। ॐ नागकेशाय नमः। ॐ व्योमकेशाय नमः। ॐ सनातनाय नमः। ॐ सगुणाय नमः। ॐ निर्गुणाय नमः। ॐ नित्याय नमः। ॐ नित्यतृप्ताय नमः। ॐ निराश्रयाय नमः। ॐ लोकाश्रयाय नमः। ॐ गणाधीशाय नमः। ॐ चतुष्षष्टिकलामयाय नमः। ॐ ऋग्यजस्सामाथर्वात्मने नमः। ॐ मल्लकासुरभञ्जनाय नमः। ॐ त्रिमूर्तये नमः। ॐ दैत्यमथनाय नमः। ॐ प्रकृतये नमः। ॐ पुरुषोत्तमाय नमः। ॐ कालज्ञानिने नमः। ॐ महाज्ञानिने नमः। ॐ कामदाय नमः। ॐ कमलेक्षणाय नमः। ॐ कल्पवृक्षाय नमः। ॐ महावृक्षाय नमः। ॐ विद्यावृक्षाय नमः। ॐ विभूतिदाय नमः। ॐ संसारतापविच्छेत्रे नमः। ॐ पशुलोकभयङ्कराय नमः। ॐ रोगहन्त्रे नमः। ॐ प्राणदात्रे नमः। ॐ परगर्वविभञ्जनाय नमः। ॐ सर्वशास्त्रार्थतत्त्वज्ञाय नमः। ॐ नीतिमते नमः। ॐ पापभञ्जनाय नमः। ॐ पुष्कलापूर्णसंयुक्ताय नमः। ॐ परमात्मने नमः। ॐ सताङ्गतये नमः। ॐ अनन्तादित्यसङ्काशाय नमः। ॐ सुब्रह्मण्यानुजाय नमः। ॐ बलिने नमः। ॐ भक्तानुकम्पिने नमः। ॐ देवेशाय नमः। ॐ भगवते नमः। ॐ भक्तवत्सलाय नमः। इति श्री अय्यप्प अष्टोत्तरशतनामावलिः सम्पूर्णम्।